ଆଜ୍ଞା ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। श्रीगुरुभ्यो नमः। हरिः ॐ। वन्देऽहं मङ्गलात्मानं भासत्वं वेदविग्रहम् याज्ञवैक्यं मुने श्रेष्ठं कृष्णं हरिहरप्रभो जितेन्द्रियं जितक्रोधं सदा ध्यानं परायणम् आनन्दं निलयं वन्दे योगानन्दमुनीश्वरम्। अस्यायरासोदमावरित्रा अत्यन्तो मासो अग्नाय पावकाः स्वेदे चायस्पात्रासो रन्सोमाः आरायो धूमकेतावो मातायोता ओपर्यावि रदन्ते यखवे स्वं नवम् द्रोषेष्वरचाः अयामिह प्रथमोऽध्याय। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। हेरस्मा आदित्योतारण्य साधयन्त मुहूर्तानं निः अग्नरवृत्राणि जङ्घानत्सामिद्धस्तुकुर आहूतः विश्वे विश्वाम्यङ्मत्मगणाय देशे नोपातिं ते य आनटशोचेरे देवातो सौम्यं मधुवायो दत्यादक्यपता अबेहुतं वातं देवं वाहन्ति केतवाः दृशे विश्वाय सूज्यम्।